श्रीरामहृदयम् श्रीमहादेव उवाच ततो रामः स्वयम् प्राह हनुमन्तमुपस्थितम् शृणुतत्त्वम् प्रवक्ष्यामि ह्यात्मानात्मा परात्मनाम् आकाशस्य यथा भेदस्त्रिभिदो दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्नये वहि ्यमपरम् दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकम् पूर्णमथा परम् आभासस्त्वपरम् बिम्बभूतमेवम् त्रिदाचितीः साभासबुद्धे कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वम् च तथा बुधै आभासस्तु मृषा कार्यमुच्यते अविच्छिन्नन्तु तद्ब्रह्मा विच्छेदस्तु विकल्पतः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनो तदा विद्या स्वकार्यैश्च नश्यत्यैव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु उप्यतां न ज्ञानं न मोक्षः स्यात्तेषां जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव कथितं तवानघ मद्भक्तिहीनाय शठायन त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमधाध्यात्मरामायणे बालकण्डे प्रथमसर्गे श्रीरामहृदयम्